अस्याम ईपीजी पाठशाला कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतम्। डॉक्टर शत्रुघ्न पाणिग्राही नाम्नाहम् अधुना श्री सोमनाथ संस्कृत विश्वविद्यालये अनुस्नातक भवने वेद विभागे कार्यरतोऽस्मि। सर्वेषां जीवानां परमम् अंतिमं लक्ष्यं वर्तते कैवल्य प्राप्तिः, मोक्ष प्राप्तिः, ईश्वर साक्षात्कारो वा। ईश्वर साक्षात्कारार्थं सर्वोत्तम उपायः वर्तते ईश्वर प्रणिधानम्। ईश्वर प्रणिधानं नाम अर्चापूजनम्। अर्चापूजनम् इत्युक्ते देवपूजनम्। तदर्थं वैदिकसाहित्ये विशेषतः ऋग्वेदे बहुविधानां देवानां विषये चर्चा श्रूयते, परन्तु तेषां देवानां कृपाप्रसाद प्राप्त्यर्थं के उपायाः अवलम्बनीया तदपि अस्माभिः ज्ञातव्यं। तत्र जीवनस्य अन्तिमसमये यदि भगवतः नामस्मरणं भवति चेत् तर्हि जीवपुरुषः परमात्मनः सत्ता अनुभवति, मोक्षप्राप्तं च करोति। परन्तु तस्य जीवस्य अन्तिमसमये अन्तिमक्षणे विष्णुः स्मरणं, भगवतः स्मरणं भवति, यः आजीवनं सम्पूर्णं जीवनकाले वा सतपथं वा सतस्य मार्गस्य अनुकरणं करोति। अतः यजमानः यज्ञसम्पादनसमये यज्ञसम्पादनात् प्रागेव व्रतग्रहणं करोति, कथयति यत् इदानीम् अहम् अनृतात् सत्यम् उपेमि। यथा अग्ने व्रतपते व्रतं चारिष्यामि तच्छकेह्यं तन्मे राध्यताम् इदमहमनृतात् सत्यमुपैमि। सत्यो वै देवः अनृतो वै मानवः। अर्थात् मानवः अनृतं वदति, असत्यभाषणं करोति, अतः सः असत्यः। परन्तु यया यज्ञकर्मणि यजमानः स्वयं व्रतग्रहणं करोति, तस्मिन् समये सः कथयति यत् इदानीम् अहम् असत्यात् सत्यपथम् आयामि, सत्यपथं गच्छामि। हे अग्नि, हे व्रतपति, अग्निर्वै देवानां व्रतपति, अतः हे व्रतपति अग्नि, तं सम्मुखे निधाय संकल्पं नयामि यत् अद्यात् आरभ्य कदाचित् असत्यं न वदामि। अत्र प्रश्नः आगच्छति, अग्निः कः? अयमेव अग्निः यमः। यास्कस्य निरुक्तं शास्त्रं यदि पश्यामश्चेत् तत्र प्रतिपादितं वर्तते अग्निरेव यम उच्यते। पुनः मनसि प्रश्नः आगच्छति, यदि अग्निः यम चेत् अन्यत्र कुत्रापि प्रमाणमस्ति वा? तत्र अस्मिन् प्रसंगे ऋग्वेदे एकः मन्त्रोऽपि श्रूयते। इंद्रं मित्रं वरुणमग्निमाहुरथ दिव्यसस पूर्णगरुत्मान् एकं सद्विप्रा बहुधा वदन्त्यग्निं यमं मातरिश्वानमाहुः। अर्थात् एक एव देवः सर्वभूतेषु गूढः इति न्यायेन एक एव देवः, वास्तविकदृष्ट्या एक एव देवः स्वस्व गुणानुसारं स्वस्व कर्मानुसारं बहुधा स्तूयते। अत्र यास्कस्य वचनानुसारं ज्ञायते अस्य जगतः
मूले काचित् एका शक्तिर्विद्यते। सा शक्तिः देवता इति पदेन अभिधीयते। जः देवः सा एव देवता। श्रूयते यदा कदा यस्य कस्य देवस्य स्तुतिर्भवति स एव देवः सर्वेषु देवेषु श्रेष्ठो भवति। स एव देवः परमेश्वरः सर्वश्रेष्ठः सर्वनियन्ता जगतः पालकः। अन्येपि सर्वे देवाः तस्य अधीने तिष्ठन्ति। जीवाः तेषाम् अनुग्रहं प्राप्नुवन्ति। अतः देवः एकः, परन्तु कर्मानुसारं स्वकीय स्वरूपमेव परिवर्तयति। अत्र प्रश्नः आगच्छति, एकः देवः परन्तु यदा स्तुतिर्भवति तदा तस्मिन् समये स एव सर्वश्रेष्ठः कथं भवति? तस्मिन् विषयेपि श्रूयते। यदा अग्निदेवस्य स्तुतिर्भवति तदा अग्निदेवः सर्वेषु श्रेष्ठः भवति। अग्निरेव सर्वा देवता इति। पुनश्च यदा सूर्यस्य स्तुतिर्भवति सूर्य एव सर्वा देवता इति ज्ञातं भवति। सूर्य आत्मा जगतस्तुषश्च। यदा रुद्रदेवस्य स्तुतिर्भवति तदा रुद्र एव सर्वश्रेष्ठः। एक एव रुद्र न द्वितीयावतस्थे। यदा विष्णोः स्मरणं भवति तदा विष्णु एव तत्र त्रिकालज्ञः। सम्पूर्णं जगत् एव विष्णुमय इति। कथम् इत्युक्ते सहस्रशीरेखा पुरुषः सहस्राख्यः सहस्रपात् शभूमेघं सर्वतः सप्रत्वात् तिष्ठदशाङ्गुलं। देवीनामपि स्तुतिर्भवति। तस्मिन् समये अपि ताः अपि सर्वश्रेष्ठा इति मन्यन्ते। यथा दुर्गादेव्याः तत्र भागम्भृणिसूक्ते श्रूयते, अहं रुद्रेभिरेव शुभेश्वराम्यहमादित्यैरुत विश्वदेवैः अहं मित्रा वरुणो भा बिभर्म्यहमिन्द्राग्नेयममस्विनो वा। अनेन प्रकारेण यदा यमदेवस्य स्तुतिर्भवति तदा यमदेवः सर्वेषु श्रेष्ठः परमेश्वरः सर्वेषां जीवानां कर्म निर्धारणं करोति। सर्वेषां जीवानां जन्म मरण स्वर्ग मोक्ष सर्वमेव निर्धारयति इति श्रूयते यमसूक्तस्य विषये। यत् यमं राजानं हविषाहुवेम इति। अर्थात यमदेवः सर्वेषु देवेषु श्रेष्ठतमः राजा। अत्र वेदे अनेकानि सूक्तानि सन्ति। तेषु यमसूक्तम् अन्यतमं वर्तते। अस्य पितृषिः अनुष्टो बृहति त्रिष्टुप् छन्दांसि यमदेवता। ऋग्वेदे यमदेवतायाः कृते आहत्य 28 संख्यकाः रुचः प्राप्यन्ते। पौराणिकमतानुसारं यमः भवति पितृलोकस्य देवता, अर्थात् पितृलोकस्य राजा यमः। यत्र मरणानन्तरं पितरः निवसन्ति तत् पितृस्थानमिति कथ्यते। तस्य स्थानस्य तस्य लोकस्य देवता यमः। निरुक्ते यमस्य गणना द्विस्थानीयदेवतारूपेण अन्तरिक्षस्थानीयदेवतारूपेण अपि श्रूयते। अत्र निरुक्तकारः यास्कः यमस्य निर्वचनं कृत्वा कथयति, यमो यच्छतीति शतः। अयं शब्दः यम उपरमो धातुः निष्पन्नः। जीवन प्रदानं करोति तथा नियमनं करोति। तस्मात् कारणात् मध्यमस्थानीयः वायुः एव यम उच्यते। यम एव वायु उच्यते, अर्थात वायुरेव यमः। पुनश्च अयमेव यमः द्विलोकस्य आदित्योपि कथितः। द्विस्थानीय आदित्योपि यमः इति कथ्यते। निरुक्तानुसारम् अग्निदेवोपि
यमसज्ञः अर्थात अग्निरपि यम उच्यते। अनेन प्रकारेण ब्राह्मण ग्रन्थानानुसारेण ज्ञायते यम शब्देन सूर्याग्निवायूनां ग्रहणं भवति। शतर्थ ब्राह्मणे श्रूयते एषो वै यमः ज एषः सूर्यः तपति। पुनः तत्रैव श्रूयते अग्निर्वै यमः अयं वै यमो यः वायुः पवते। अत्रापि वायुःपि यमः अग्निरपि यमः आदित्योऽपि यमः। अर्थात त्रिषु लोकेषु त्रय एव देवाः भवन्ति अग्निवायु सूर्यभेदेन। एते त्रय एव देवाः एव यमे एव सम्बन्धाः सन्ति। अतः यमः सर्वश्रेष्ठः परमेश्वरः इति ज्ञायते। यमः प्राणदेवता विद्यते, सः मार्गदर्शकः। वैदिकमन्त्राणां मतेन यमदेवस्य पिता विवस्वान् अस्ति तथा त्वष्टुः पुत्री शरण्यी तस्य माता अस्ति। यमस्य सम्बन्धः वरुणाग्नि बृहस्पतिभिः सह वर्तते। अग्निः यमस्य परमं मित्रं पुरोहितं च इति प्रोक्तः। तत्र यमः पितृदेवः, तस्मात् अंगिरसः विशेषतः सम्बन्धे स्थितः। यमः इत्यस्य अर्थः भवत्येव युगलम्। यमः जीवानां कार्यनिर्णयं करोति, सः प्रेतात्मानं प्रकाशयुक्तं स्थलं प्रापयति। यमस्य कृते सोमरसाभिषेकः तथा घृताहुतिः प्रदीयते। सः स्वयमेव यज्ञस्थलम् आगत्य स्वकीय यज्ञं भागं स्वीकरोति। तस्मात् कारणात् सः यज्ञकर्मणि स्तूयते। अत्र उल्लुकः कपोतः च एतस्य यमराजस्य दूतो भवतः। चतुरक्षः, दीर्घघोणा तथा कुक्कुरः एते यमराजस्य सेवकाः सन्ति। एते मार्गस्य रक्षणं कुर्वन्ति, मृतकं यमसमीपं नयन्ति। शवदाह संस्कारसमये अस्य सूक्तस्य पाठो भवति। अतः स्पष्टं भवति यत् वैदिकयुगेपि शवदाह संस्कार प्रथा आसीत्। अस्तु, इदानीं यमसूक्तस्य प्रथममन्त्रः पठामः। ओम परेयिवाशं प्रवतो महीरनु बहुभ्य पन्थामनुपस्पसानं वैवस्वतं संगमनं जनानां यमं राजानं हविषादुहस्य। पदपाठः। परेयिवाशं प्रवतः महिः अनु बहुभ्यः पन्थाम् अनुपस्पसानं वैवस्वतं समगमनं जनानां यमं राजानं हविषा दुवस्य। अन्वयः। प्रवतः महिः अनुपरेयिवाशं बहुभ्यः पन्थाम् अनुपस्पसानं वैवस्वतं जनानां संगमनं राजानं यमं हविषा दुवस्य। पदार्थः। प्रवतः अर्थात जीवितावस्थायां प्रकृष्टकर्म कृतवतः। महिः जनानां मरणानन्तरं तेषां कर्मफलानुसारं तत्तत् भूरादिलोकान् अनुपरे मेवाशं क्रमेण प्रापितवन्तं। बहुभ्यो धर्मकृतिभ्यः पुण्यकृतिभ्यो वा पन्थाम् अर्थ मार्गम् अनुपस्पसानं स्वस्वस्थाने विविघ्नन्तम् अर्थात विभिन्नेभ्यः पुण्यकृतिभ्यो जनेभ्यः पुण्यमात्रानुसारं स्थानं प्रदत्तं यमं स्पशि। स्पशि अर्थ बन्धनार्थे अस्ति। पापपुण्य कर्मानुसारं मृतान् जीवात्मानः तत्तद्देशेन सम्बन्धान् कुर्वन्तं यमं वैवस्वतं विवस्वतः सूर्यस्य पुत्रं यमं जनानां अर्थात जीवानां लोकानां वा संगमनं स्वर्गादिलोकं प्रति गमयितारं गन्तव्यस्थानरूपं वा राजानं सर्वेश्वरं लोकस्वामिनं वा यमं लोकनियन्ताकं यमदेवं हे राजान हे यमदेव त्वं हविषान्नादिभिः अर्चनीय यज्ञदेव्यैः दुवस्य पूजय परिचर वा। व्याख्या भवति। हे यजमान सत्कर्मानुष्ठातॄन् जनान् तत्कर्मभोग योग्य प्रदेशान् नयन्तं पुण्यशीलानां स्वर्गमार्गमबाधमानं पापिनः पुरुषान् निम्नलोकं नयमानं सूर्यपुत्रं यमं सर्वेश्वरं पुरोडासादीना
हविषा पूजय। द्वितीय मंत्रः यमो न गातुं प्रथमो विवेद नैषा गव्योतिरपभर्तवाऊ जत्रा न पूर्वे पितरः परेयुरेना यज्ञानः पथ्या अनुस्वाहा। पदपाठः यमः नः गातुं प्रथमः विवेद न एषा गव्युतिः अपभर्तवै उ इति यत्र नः पूर्वे पितरः परायुः येन यज्ञानाः पथ्याः अनु स्वाहा। अन्वयः प्रथमो यमः नः गातुं प्रथमं विवेद एषा गव्युतिः उ अपभर्तवे न यत्र नः पूर्वे पितरः परेयुः येन यज्ञानाः स्वाहा पथ्याः अनु। पदार्थः प्रथमः सर्वेषां मुख्यः सर्वेषु प्रथमः वा यमः यमराजः नः अस्माकं सर्वेषां मानवानां जीवानां वा गातुं शुभम अशुभम च कर्म चित्रगुप्तमाध्यमेन विवेद जानाति। एषा प्रसिद्धा शास्त्रोपदिष्टा गव्युतिः यमराजस्य नियमान् मार्गान् वा यु निश्चितरूपेण अपभर्तवे अपहर्तवे अपहर्तुम् अनपनेतुं वा न भवति अर्थात मार्गस्य अतिक्रमणं कर्तुं न प्रभवति। जत्र नः पूर्वे पितरः परेयुः येन मार्गेण अस्माकं ये पूर्वजः गतवन्तः विनाशेन मृत्युं तीर्त्वा विद्या मृतमश्नुते अर्थात विद्या अविद्या उभयोः सम्मिश्रणरूप आचरितवन्तः ये अस्माकं पूर्वजाः यस्मिन् मार्गे गतवन्तः पूर्वे पितरः जाताः नाम परेयुः येन तेनैव अस्माकं पूर्वज प्रदर्शित जीवमार्गेण पूर्वजैः प्राप्तमार्गेणैव यज्ञानाः उत्पन्नाः सर्वे स्वः स्वकीयाः पथ्याः कर्मफलपन्थिनो भवन्तः अनुगच्छन्ति अनुगमनं विधास्यन्ति इति भावः। व्याख्या सर्वेषु देवेषु प्रथमो यमराजः एव अस्माकं सर्वेषां मानवानां विहितकर्मफलं जानाति। वयं किं कुर्मः तत्सर्वं सः जानाति। सर्वेषां जन्म मरण जीवन स्वर्ग मोक्ष प्रबन्धनस्य अधीनं यमस्य अधीनं त्वात् तत्र तस्य यमस्य अतिक्रमणं न केनापि जीवेन सांसारिकेण वा कर्तुं शक्यते। येन मार्गेण अस्माकं पूर्वजाः गताः तेनैव मार्गेण सर्वे जीवाः स्वस्वकर्मानुसारं गमिष्यन्ति इति भावः। तृतीय मंत्रः मातळी कव्यैर्यमो अंगिरोभिर्बृहस्पतिर्रुक्वभिर्वावृधानः यांश्च देवा वावृध्युर्ये च देवान् स्वाहान्ये स्वधयान्ये मदन्ति। पदपाठः मातळी कव्यैः यमः अंगिरभिः बृहस्पतिः रुक्वभिः ववृधानः यान् च देवाः ववृधुः ये च देवान् स्वाहा अन्ये स्वधया अन्ये मदन्ति। अन्वयः मातळी कव्यैः वावृधानः यमः अंगिरोभिः बृहस्पतिः रुक्वभिः देवाः च यान् ववृधुः ये च देवान् अन्ये स्वाहा मदन्ति अन्ये स्वधया मदन्ति। पदार्थः मातळी इंद्रस्य सारथिः कव्यैः कव्यनामकैः पितृभिः कव्यभागभिर्वा पितरैः अर्थात् पितॄणां भोज्यं कव्यं हव्यं च देवानां। पितॄणां भोजनं भवति कव्यं देवानां भोजनं भवति हव्यं। वावृधानः समृद्धो भवति वर्धमानो वा भवति। यमः यमराजः अंगिरोभिः अंगिरोनामकैः पितृभिः सह बृहस्पतिर्देवः रुक्वभिः स्तुतिपरैः वचनैः वावृधानो भवति इति। अथवा रुक्वभिः पितृपुरुषैः सह बृहस्पतिर्वर्धमानो जायते। देवाश्च यान् इंद्रादिदेवाः यान् कव्यादिभागः ववृधुः वर्धयन्ति ये च कव्यभागादयः पितरश्च देवान् पितरश्च
देवान् इंद्रादिदेवान् वर्धयन्ति तेषु अन्ये देवविशेषाः इंद्रादयः स्वाहा वदन्ति स्वाहाकारोच्चारणपूर्वक हविप्रदानेन तेभ्यः प्रसीदन्ति अन्ये स्वधया अर्थात अन्ये देवातिरिक्ता कव्यभागादयः पितरः स्वधोच्चारपूर्वकं भोज्यपेयादि प्रदानेन तृप्यन्ति इति भावः। व्याख्या स्वसारथेः मातलेः प्रभु इन्द्रः कव्याभिधिः पितृभिः सह वर्धते यमः अंगिरोभिः पितृविशेषैः सह वर्धते स्तुतिक्रिया प्रधानैः ऋक्वभिः पितृविशेषैः बृहस्पतिदेवः समृद्धि अवाप्नोति तत्र इंद्रादयो देवाः यान् पितॄन् वर्धयन्ति तथा ये पितरः इंद्रादिदेवान् वर्धयन्ति तेषु देवाः स्वाहाकारेण समृद्धाः जायन्ते तथा पितरः स्वधाकारेण तृप्ताः जायन्ते। चतुर्थ मंत्रः इमं यम प्रस्तरमाहि सिदांगिरोभिः पितृभिः संविदानः आत्वा मंत्रः कविशस्ता वहन्त्वेना राजन् हविषा मादयस्व। पदपाठः इमं यम प्रस्तरम आ हि सिद अंगिरभिः पितृभिः संविदान आ त्वा मंत्राः कविशस्ताः वहन्तु एना राजन् हविषा मादयस्व। अन्वयः यमः अंगिरोभिः पितृभिः संविदानः इमं प्रस्तरम् आसीद हि कविशस्ताः मंत्राः त्वा आवहन्तु राजान् एना हविषा मादयस्व। पदार्थः हे यम अंगिरोभिः पितृभिः एतन्नामकैः पितृविशेषैः संविदानः ऐकमत्यं गतस्त्वम् इमं प्रस्तरं पूर्वदृश्यमानं यज्ञमण्डपे विस्तीर्णम् आसनम् अर्थात विस्तीर्णे वा यज्ञे या यज्ञमण्डपे आसीद आगत्य उपविश हि यतो हि कविशस्ताः ऋत्विभिः प्रयुक्ताः कविशस्ताः नाम ऋत्विभिः प्रयुक्ताः मंत्राः देवतास्मारकाः मंत्राः अनुष्ठानस्मारकाः मंत्राः त्वाम् आवाहन्तु तव आवाहनं कुर्वन्तु इति अर्थः। तस्मात् हे राजन् यम एना हविषा एतेन यजमान प्रदत्तेन हविद्रव्येण यजमानान् मादयस्व हर्षय प्रसादय वा अर्थात फल प्रदानेन यजमानं प्रसादय इति। व्याख्या हे यम अंगीरो नामकैः पितृभिः सह अस्मिन् विस्तीर्ण यज्ञे आगत्य उपविश यतो हि ऋत्विभिः मंत्रोच्चारण माध्यमेन त्वम् आहूतः तस्मात् कारणात् त्वस्मै प्रदत्त हविभिः प्रसन्नो भूत्वा यजमानमपि यज्ञफल प्रदानेन प्रसादय। पंचम मंत्रः अंगीरोभिरागैः यज्ञेभिर्यम वैरूपैरिह मादयस्व विवस्वन्तं हुवे यः पिता तेऽस्मिन् यज्ञे बर्हिष्यानि सद्य। पदपाठः अंगिरभिः आ गहि यज्ञीयेभिः यम वैरूपैः इह मादयस्व विवस्वन्तं हुवे यः पिता ते अस्मिन् यज्ञे बर्हिषि आ निषद्य। अन्वयः यमः वैरूपैः यज्ञीयेभिः अंगिरोभिः आगहि इह मादयस्व यः ते पिता अस्मिन् यज्ञे विवस्वन्तं हुवे सः बर्हिषि आ निषद्य। पदार्थः यम हे यमराज वैरूपैः विविध रूपयुक्तैः यज्ञेभिः यज्ञयोग्यैः यज्ञेषु आवाहनाैः इत्यर्थः अंगिरोभिः अंगिरनामकैः पितृविशेषैः आगैः आगहि नाम आगच्छ
यह अस्मिन् यज्ञे यज्ञेऽस्मिन् मादयस्व यजमानं हर्षय यजमानं तुर्पय। जह जे पिता जस्ते जनकः अस्मिन् यज्ञे अनुष्ठीयमाने कर्तुविशेषे तं जनकम् अर्थात विवस्वन्तं सूर्यं सूर्यस्य यमस्य जनकं सूर्यः इति हुवे आह्वयामि। सः बर्हिषि आस्तीर्ण कुशेषु बर्हि नाम कुशः कुशविशेषः कौशं बर्हि इति तत्र कात्यायनश्रौतसूत्रे श्रूयते। आनिषद्य उपविश्य यजमानं हर्षयतु अर्थात कुशासने उपविश्य यजमानं हर्षयतु। हे यम व्याख्या हे यम विविध रूपधारिभिः अंगिरोभिः पितृविशेषैः सह त्वम् आगच्छ। अत्र आगत्य यज्ञेऽस्मिन् यजमानं हर्षय। तव पितरं विवस्वन्तम् अस्मिन् यज्ञे आह्वयामि। सः कुशेषु उपविश्य यजमानं हर्षयतु। अंगिरसो नः पितरो नवग्वा अथर्वाणो भृगवः सोम्यासः तेषां वयं सुमतौ यज्ञियानाम् अपि भद्रे सौमनसे स्याम। पदार्थः अंगिरसः अंगिरो नामकः पितरः अथर्वाणः अथर्वनामकः पितरः भृगवः नः पितरः भृगवंशीयाः अस्माकं पितरः अथवा भृगुनामकः पितरः। नवग्वाः अभिनवगमनयुक्ताः नूतनवत प्रतीयमानत्वात् प्रीतिदर्शनाः वा सौम्यासः सोमरसप्रिया सोममहन्तीति सौम्याः ते सौम्यासः। वयं यजमानः मंत्रद्रष्टारः ऋषयो वा तेषाम् उपर्युक्तानां यज्ञियानां यज्ञर्हाणां पितॄणां सुमतौ कुपाप्रधानबुद्धौ अनुग्रहमतौ शुभनमतौ वा सर्वदा स्याम तिष्ठेम। अपि तथैव च तेषां भद्रे कल्याणे सौमनसे शुभसंकल्पात्मके मनसि सर्वदा तिष्ठेम इति भावः। व्याख्या अस्माकम् अंगिरसः अथर्वनामकः भृगवः च एते त्रिविधः पितरः यज्ञेषु आगताः सन्ति तथा च ते अत्यन्तमेव दिव्यस्वरूपाः सोमरसपानस्पृहाः सन्ति। अतो वयं यजमानः मंत्रद्रष्टारः ऋषयो वा तेषां यज्ञर्हाणां पितॄणां सर्वदा कल्याणमतौ तिष्ठेम। तथैव च तेषां सुन्दरमनसि कल्याणे च स्याम। अर्थात यथा तेषां शुभं मनः तथा एव अस्माकं यजमानानां वा स्यात् तथा च भद्रात्मकं तेषां पितॄणां मनः तथैव अस्माकं वा भवतु इति। अथवा तेषां पितॄणां भद्रात्मके मनसि अस्माकं भागोस्तु तथैव च सौमनसे कल्याणफले वयं सर्वदा तिष्ठेम इति। सप्तममन्त्रः प्रेहि प्रेहि पथिभिः पूर्वेभिर्यत्र नः पूर्वे पितरः परेयुः उभा राजानाश्वधया वदन्ता यमं पश्यसि वरुणं च देवम्। पदपाठः प्र इहि पथिभिः पूर्वेभिः यत्र नः पूर्वे पितरः परायुः उभा राजाना स्वधया मदन्ता यमं पश्यसि वरुणं च देवम्। अन्वयः यत्र नः पूर्वे पितरः परेयुः पूर्वेभिः पथिभिः प्रेहि प्रेहि स्वधया मदन्ता राजाना यमं वरुणं च उभा देवं पश्यासि। पदार्थः यत्र
यस्मिन् स्थाने स्वर्गे पितृलोके वा नः अस्माकं यजमानानां पूर्वपितरः पूर्वतनीयाः पितरः पितामहादयः वा परैः पूर्वेभिः पूर्वकालभवैः पथिभिः मार्गैः प्रेहि प्रेहि शीघ्रं गच्छ तत्र गत्वा च स्वधया स्वधा इति अन्नं नाम पितृभोजनानि अन्नेन मदन्ता तृप्यन्तः राजानौ नृपो वा यमं यमदेवं वरुणं च वरुणदेवं च उभौ यमवरुणौ देवं द्वौ देवौ दिव्यलोकवास्तव्यै सहैव पश्यासि पश्य। व्याख्या हे पित त्वं पूर्वजातैः पितृलोकप्रयातैः पूर्वपुरुषैः सह पूर्वनिर्मित पितृलोकमार्गैः यमलोकमार्गैरिव अतिशीघ्रं गच्छ। तत्र पितृयोग्य भोज्यान्नैः तृप्यन्तः तत्रैव उभौ यमवरुणौ राजाना अवप्यवलोक्यं तेषां शीघ्रमेव सान्निध्यमवाप्य त्वमपि दिव्यस्वरूपम् अवधार्य तत्र दिव्यसमाजे स्थितो भवतु इत्यर्थः। अष्टममन्त्रः संगच्छस्व पितृभिः संयमेनेष्टा पूर्तेन परमे व्योमन् हित्वायावद्यं पुनरस्तमेहि संगच्छस्व तन्वा सुवर्चः। संगच्छस्व पितृभिः संयमेन इष्टापूर्तेन परमे व्योमन् हित्वाय अवद्यं पुनः अस्तम आ इहि सं गच्छस्व तन्वा सुवर्चाः। अन्वयः परमे व्योमन् पितृभिः संगच्छस्व संयमेन इष्टापूर्तेन अवद्यं हित्वाय पुनः अस्तम आ इहि सुवर्चाः तन्वा संगच्छस्व। पदार्थः परमे व्योमन् सर्वोत्तमे आकाशे स्वर्गाख्य स्थाने वा पितृभिः सह पूर्वजैः सह संगच्छस्व तिष्ठतान् लभस्व इति भावः। तेषां संगतिं समाजं वा लभस्व। संयमेन यमदेवतया सह संगतिं लभस्व। इष्टापूर्तेन वैदिक धर्मानुष्ठान जनितेन फलेन च सह संगतिं लभस्व। अवद्यं हित्वाय गर्हितं पापं विहाय पुनः भूयोपि अस्तम आगहि स्वकीयं पितृलोकं भूतं प्राकृतिकं स्थानं स्वर्गाख्यं वा लोकं मूलं वा गृहम् अस्तं व्रियमाणं गृहम् इति सायणः कथयति। अतो अस्मिन् पक्षे सर्वैः व्रियमाणमिदं गृहम् आइहि मर्यादापूर्वकम् आगच्छ। तथा च अत्रागत्य सुवर्चाः तन्वा संगच्छस्व दिव्य शरीरेण आत्मानम् अलम कुरु। व्याख्या हे पिता उत्कृष्ट स्वर्गे स्वपितृभिः सह संगच्छस्व यमेन स्वधर्मानुष्ठान फलेन च संगच्छस्व मैत्रीं च लभस्व। तत्रैव च श्रौत स्मार्तानुष्ठित कर्मणा सुफलम् अवाप्य रमस्व। माययोपहितं पांचभौतिकं पापात्मकं शरीरं परित्यज्य पुनरेव जन्म ग्रहणात् पूर्वतनीयं स्ववरणीये गेहे पितृलोके स्वर्गात्मके वा गृहे आगत्य दिव्यं शरीरं शुद्ध ब्रह्मात्मकम् अवाप्य अत्रैव अनन्तकालं यावत् तिष्ठत् इति तात्पर्यम्। अतः निष्कर्षरूपेण वक्तुं शक्यते यत् यमराजः जनानां मरणोत्तरं पुण्यात्मानां कृते पुण्यलोकं स्वर्गलोकं दर्शयति, पापी जनानां नरकं प्रेषयति। अतः मनसि प्रश्नः आगच्छति कथं यमः जानाति एषः पापी एषः पुण्यात्मा इति। एषः पापी जनः एषः पुण्यात्मा जनः इति यमस्य गुप्तचरः चित्रगुप्तमाध्यमेन यमः सर्वं जानाति। अपि च यमः परमेश्वरः सर्वज्ञः सर्वेषु श्रेष्ठः इत्यपि वयं पूर्वे आलोचितवन्तः।
अतः अस्माकं सर्वेषां जन्म मरण स्वर्ग मोक्ष सर्वं तस्याधीने वर्तते। यमराजः अतीव पुण्यवन्तः दयावन्तः धर्मज्ञः निष्ठावान् देवः वर्तते। नमो नमः।